ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರು ಹಾಗೂ ದುರ್ಗಾ ಮಾತೆ ಅಣ್ಣ ತಂಗಿ. ಇವರಿಬ್ಬರು ಅಣ್ಣ ತಂಗಿ ಹೇಗೆ ಆದರು ಎಂದು ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಕೇಳುತ್ತಿರುವ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ನಾರಾಯಣ ದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಬ್ರಹ್ಮವೈವರ್ತ ಮಹಾಪುರಾಣದಲ್ಲಿರುವ ದುರ್ಗಾ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಳ್ಳಲಾಗಿದೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ನಾರಾಯಣಕೃತ ದುರ್ಗಾ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದರೆ ಸರ್ವದೇವರ ಆಶೀರ್ವಾದ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಭಕ್ತರ ಎಲ್ಲ ಕಾರ್ಯಗಳು ಯಾವುದೇ ಅಡೆತಡೆಯಿಲ್ಲದೆ ಸುಗಮವಾಗಿ ಪೂರ್ಣಗೊಳ್ಳುತ್ತದೆ. ಎಲ್ಲ ರೀತಿಯ ದೋಷಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ, ಪಿತೃದೋಷ ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಮತ್ತು ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮುಖ್ಯವಾಗಿ ಈ ಮಂತ್ರ ಮನೆಗೆ ಹಾಗೂ ಜೀವನಕ್ಕೆ ಸಂರಕ್ಷಣೆಯನ್ನು ನೀಡುತ್ತದೆ ಹಾಗೂ ವಿಪತ್ತಿನ ಪರಿಸ್ಥಿತಿಯಿಂದ ಹೊರಗೆ ತೆಗೆಯುತ್ತದೆ. ಈಗ ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರು ಹಾಗೂ ಪಾರ್ವತಿ ತಾಯಿ ಅಣ್ಣ ತಂಗಿ ಹೇಗಾದರು ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಇದಕ್ಕೆ 2 ಕಾರಣಗಳಿವೆ. ಮೊದಲನೇ ಕಾರಣ, ತಾಯಿ ಪಾರ್ವತಿ ಶಿವದೇವರನ್ನು ಪತಿಯನ್ನಾಗಿ ಪಡೆದುಕೊಳ್ಳುವುದಕ್ಕೋಸ್ಕರ ಘೋರ ತಪಸ್ಸು ಮಾಡುತ್ತಿದ್ದಾಗ ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರು ಪಾರ್ವತಿ ತಾಯಿಗೆ ಕಾಲಕಾಲಕ್ಕೆ ನೀರನ್ನು ಕುಡಿಸುತ್ತಿದ್ದರು. ಎರಡನೇ ಕಾರಣ, ಶಿವಪಾರ್ವತಿಯರ ವಿವಾಹದಲ್ಲಿ ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರು ಪಾರ್ವತಿ ತಾಯಿಯ ಅಣ್ಣನ ಸ್ಥಾನದಲ್ಲಿ ನಿಂತು ಮದುವೆಯ ಎಲ್ಲ ಶಾಸ್ತ್ರಗಳನ್ನು ಪೂರ್ತಿ ಮಾಡಿದ್ದರು. ಈ 2 ಕಾರಣದಿಂದ ಪಾರ್ವತಿ ತಾಯಿ ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರನ್ನು ತಮ್ಮ ಅಣ್ಣ ಎಂದು ಕರೆಯುತ್ತಾರೆ ಮತ್ತು ಶ್ರೀಮನ್ನಾರಾಯಣ ದೇವರು ಪಾರ್ವತಿ ತಾಯಿಯನ್ನು ತಮ್ಮ ತಂಗಿ ಎಂದು ಕರೆಯುತ್ತಾರೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಪಂಚಮುಖ ರುದ್ರದೇವರ ಇನ್ನೊಂದು ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಪಂಚವಕ್ತ್ರ ಶಿವ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು BHM Shivabasayya. Shivabasayya ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ? ಎ ಮಾರ್ಗಶೀರ್ಷ ಮಾಸ, ಬಿ ಶ್ರಾವಣ ಮಾಸ, ಸಿ ಪುಷ್ಯ ಮಾಸ, ಡಿ ಆಷಾಢ ಮಾಸ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ನಾರಾಯಣಕೃತ ದುರ್ಗಾ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ದುರ್ಗಾಯೈ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಕಾರ್ಯಾರ್ಥೇ ಸಗುಣಾ ತ್ವಂ ಚ ವಸ್ತುತೋ ನಿರ್ಗುಣಾ ಸ್ವಯಂ ತ್ವಂ ಸ್ವಾಹಾ ದೇವದಾನೇ ಚ ಪಿತೃದಾನೇ ಸ್ವಧಾ ಸ್ವಯಂ ಸತಾಂ ಸಂಪತ್ಸ್ವರೂಪಾ ಶ್ರೀರ್ವಿಪತ್ತಿರಸತಾಮಿಹ. ಕಾರ್ಯಾರ್ಥೇ ಸಗುಣಾ ತ್ವಂ ಚ ವಸ್ತುತೋ ನಿರ್ಗುಣಾ ಸ್ವಯಂ ತ್ವಂ ಸ್ವಾಹಾ ದೇವದಾನೇ ಚ ಪಿತೃದಾನೇ ಸ್ವಧಾ ಸ್ವಯಂ ಸತಾಂ ಸಂಪತ್ಸ್ವರೂಪಾ ಶ್ರೀರ್ವಿಪತ್ತಿರಸತಾಮಿಹ. ಕಾರ್ಯಾರ್ಥೇ ಸಗುಣಾ ತ್ವಂ ಚ ವಸ್ತುತೋ ನಿರ್ಗುಣಾ ಸ್ವಯಂ ತ್ವಂ ಸ್ವಾಹಾ ದೇವದಾನೇ ಚ ಪಿತೃದಾನೇ ಸ್ವಧಾ ಸ್ವಯಂ ಸತಾಂ ಸಂಪತ್ಸ್ವರೂಪಾ ಶ್ರೀರ್ವಿಪತ್ತಿರಸತಾಮಿಹ. ಕಾರ್ಯಾರ್ಥೇ ಸಗುಣಾ ತ್ವಂ ಚ ವಸ್ತುತೋ ನಿರ್ಗುಣಾ ಸ್ವಯಂ ತ್ವಂ ಸ್ವಾಹಾ ದೇವದಾನೇ ಚ ಪಿತೃದಾನೇ ಸ್ವಧಾ ಸ್ವಯಂ ಸತಾಂ ಸಂಪತ್ಸ್ವರೂಪಾ ಶ್ರೀರ್ವಿಪತ್ತಿರಸತಾಮಿಹ. ಕಾರ್ಯಾರ್ಥೇ ಸಗುಣಾ ತ್ವಂ ಚ ವಸ್ತುತೋ ನಿರ್ಗುಣಾ ಸ್ವಯಂ ತ್ವಂ ಸ್ವಾಹಾ ದೇವದಾನೇ ಚ ಪಿತೃದಾನೇ ಸ್ವಧಾ ಸ್ವಯಂ ಸತಾಂ ಸಂಪತ್ಸ್ವರೂಪಾ ಶ್ರೀರ್ವಿಪತ್ತಿರಸತಾಮಿಹ. ಕಾರ್ಯಾರ್ಥೇ ಸಗುಣಾ ತ್ವಂ ಚ ವಸ್ತುತೋ ನಿರ್ಗುಣಾ ಸ್ವಯಂ ತ್ವಂ ಸ್ವಾಹಾ ದೇವದಾನೇ ಚ ಪಿತೃದಾನೇ ಸ್ವಧಾ ಸ್ವಯಂ ಸತಾಂ ಸಂಪತ್ಸ್ವರೂಪಾ ಶ್ರೀರ್ವಿಪತ್ತಿರಸತಾಮಿಹ. कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं। त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह। कार्यार्थे सगुणा त्वं च वस्तुतो निर्गुणा स्वयं त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं। सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह।